శ్రీ గురుభ్యో నమః. శ్రీ మాత్రే నమః. శ్రీ జ్వాలాముఖి స్తోత్రం. జాజ్వల్యమాన వపుషా దశ దిగ్విభాగాన్ సందీపయంత్యభయపద్మగదావరాఢ్య సింహస్థితా శశికళాభరణాత్రినేత్ర జ్వాలాముఖీ హరతు మోహతమః సదా నః. ఆబ్రహ్మకీటజననీం महिषीं शिवस्य मुग्धस्मितां प्रलयकोटिरविप्रकाशं ज्वालामुखीं कनककुण्डलशोभितां सां वन्दे पुनः पुनरपीह सहस्रकृत्वः. देदीप्यमानमुकुटद्युतिभिश्च देवैर्दासैरिव द्विगुणिताङ्घ्रिनखप्रदीप्तिम् ज्वालामुखीं सकलमङ्गलमङ्गलां तामम्बां नतोऽस्म्यखिलदुःखविपत्तिदग्ध्रीं. क्षित्यभूतास पवनाम्बरसूर्यचन्द्रयष्ट्राख्यमूर्तिममलानपि पावयन्तीं ज्वालामुखीं प्रणतकल्पलतां शिवस्य साम्राज्यशक्तिमतुलां महतीं नमामि. नौमीश्वरीं त्रिजगतो भयदानशौण्डां ज्वालामहार्यभवजालहरां नमामि. मोहान्धकारहरणे विमलेन्दुकान्तिं देवीं सदा भगवतीं मनसा स्मरामि. दुष्कर्मवायुभिरितस्तत एव दीप्तै पापज्वलज्वलनजातशिखाकलापै दग्धं तजीवयतु मां परितोलुठन्तं देवी दयाद्रहृदयामृतपूर्णदृष्ट्या. ज्वालामुखी ज्वलदनल्पलयाग्रिकोटिरोचिष्मती रविशशिप्रतिभानकर्त्री भक्तस्य भर्गवपुषा भवभर्जनाय भूयात् सदाभ्युदयदानवतान्यमुख्य. त्वं चौषधी समकुटाहमसाध्यरोगस्त्वं चित्प्रदीप्तरहमत्र भवान्ध्यमग्रः. त्वं चाम्बकल्पतरुरेवमहं च भिक्षुर्ज्वलामुखि प्रकुरु देवि यथोचितं मे. यद्ध्यानकेसरिसमाक्रमणोत्तभीतेर्मर्मर्व्यधाजनकदुःखशतानि सद्यः गोमायवन्ति परितो भृशकान्दिशीकानस्मांश्च पालयतु सैव भवाब्धिदुःखात्. ज्वालामुखि क्षणमपीह विलम्बमम्बनार्तो ह्यनर्थपतितः सहते विपन्नः हस्तस्थितामृतकमण्डलुवारिणैव मां मूर्छितं झुटिति जीवयतापतप्तम्. बाह्यान्ध्यनासनविधौ रविचन्द्रवाह्निज्योतिंषि देवी दयाया जनयः पुरा त्वम्. एतत्तु रूपमखिलान्तरमोहरात्रित्वान्तान्तकारि तव यत् स्फुरता ददोऽन्तः. मन्ये त्रिधामनयने नयनत्रयं ते भक्तार्तिनाशननिमित्तविलोकनाय. मातः परं यदपि देवी तथाप्यधन्यस्त्रदृष्टिपातरहितोऽस्म्यः. मातः परं यदपि देवी तथाप्यधन्यस्त्वदृष्टिपातरहितोऽस्म्यहहाहतोऽस्मि. सत्यं ब्रवीमि शृणु चित्तमधान्धमूर्ख मागाः कदापि विषयान् विषमान् विषाक्तान्. ईसीमपारकरुणां भवभीतिभेत्रीमम्बां भजस्व सततं परसौख्यदात्रीं. त्वं मे महेशि जननी परमार्तिहर्त्री. त्वं मे पिता हिततमस्त्वमहेतुबन्धुः.
त्वं मे भवाब्धितरणे दृढनौस्त्वमेव दुःखामयाधिहरणे चतुरश्च वैद्यः ज्वालां जगज्जननसंहरणस्थितीनां हेतुं गतिं मुषितलज्जितदुःखितानाम् उन्मोचनां च भवबन्धनदुर्गतीनां त्वां नौमि नौमि शरणं शरणागतानां ज्वालामुखीस्तवमिमं शृणुयात् पठेद्वा यः श्रद्धया परमया बहुभक्तियुक्तः भूयात् सदग्धबहुजन्मशतार्चिताघो विघ्नोऽप्यनेकजननाधितराज्यभूमिः इति श्रीज्वालामुखी स्तोत्रम्।